नमस्ते सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। अस्मिन् वर्षस्य केरळराज्यविद्यालयमहोत्सवमेलायाः रङ्गवेदी त्रिशूर् नगरः भवेत्। कायिकमेला च विद्यालय ओलिम्पिक्स् इति नूतननाम्ना अनन्तपुरी नगरेपि संघाटयितुं निश्चिताय च। विद्याभ्यासमन्त्री श्री वि शिवन्कुट्टी महोदयः वार्तासम्मेलने इत्थं प्रस्तौत्। कायिकमेला अक्टोबर् मासस्य 22 दिनादारभ्य 27 दिनपर्यन्तं, विद्यालयकलामेला च नवम्बर् 27 दिनादारभ्य 30 दिनपर्यन्तम् आचरितुं च निश्चिताय। शास्त्रमेला पालक्काड जिल्लायां विशिष्टविद्यालय कलोत्सवः मलप्पुरम जिल्लायां च कर्तुं पद्धतिः आविष्करोति। अस्मिन् वर्षे श्रावणदिनं सेप्टेम्बर् मासस्य 5 दिने आगच्छति इत्यतः अध्यापकदिनसमारोहः सेप्टेम्बर् मासस्य 9 दिने आचरितुं च निश्चिताय इति विद्याभ्यासमन्त्री प्रस्तौत्। अतीत 5 मासे केरळराज्ये बभ्रम्यमाणशुनकानां दंशने 1,65,130 जनाः चिकित्सार्थमातुरालयम् आगतवन्तः। बहवः जनाः मृताश्च। शुनकदंशनं निरोद्धुं मिशन् राबिस् इति दौत्यं गोवासङ्घस्य साहाय्येन शुनकानां कृते महा वैक्सिनेशन् इति नाम्ना यज्ञं च आचरेत्। शुनकग्राहिणां साहाय्येन शुनकान् निगृह्य वैक्सिनेशन् दत्त्वा कर्णयोः रेखाङ्कितं च कर्तुं कोच्चि महानगरपालकसङ्घः निश्चिताय। धन्यवादः।